श्री आदित्य द्वादश नाम स्तोत्रम्। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं न नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं न नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं न नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं न नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठमं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्, द्वादशं सूर्य एव च, द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं न नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरते ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। आदित्यः प्रथमं नामं,
द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः
पञ्चमं तु सहस्रांशुः षष्ठमं चैव त्रिलोचनः सप्तम हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तम् दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं न नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्य लभते मोक्षमेव च। इति श्री आदित्य द्वादशनाम स्तोत्रम् सम्पूर्णम्।